नमः। ओम विरूपाक्षाय नमः। ओम कपर्दिने नमः। ओम नीललोहिताय नमः। ओम शंकराय नमः। ओम शूलपाणिये नमः। ओम कट्वाङ्गिने नमः। ओम विष्णुवल्लभाय नमः। ओम श्रीकृष्णाय नमः। ओम अंबिकानाथाय नमः। ओम श्रीकंठाय नमः। ओम भक्तवत्सलाय नमः। ओम भवाय नमः। ओम शर्वाय नमः। ओम त्रिलोकेशाय नमः। ओम शितिकंठाय नमः। ओम शिवाप्रियाय नमः। ओम उग्राय नमः। ओम कपालिने नमः। ओम कामार्य नमः। ओम अंधकासुसूदनाय नमः। ओम गंगाधराय नमः। ओम ललाटाक्षाय नमः। ओम कालकालाय नमः। ओम कृपानिधये नमः। ओम भीमाय नमः। ओम परशुहस्ताय नमः। ओम मृगपाणये नमः। ओम जटाधराय नमः। ओम कैलासवासिने नमः। ओम कवचिने नमः। ओम कठोराय नमः। ओम त्रिप्रांतकाय नमः। ओम वृषांकाय नमः। ओम वृषभारूढ़ाय नमः। ओम भस्मोद्धूलितविग्रहाय नमः। ओम सामप्रियाय नमः। ओम स्वरमयाय नमः। ओम त्रयीमूर्तये नमः। ओम अनीश्वराय नमः। ओम सर्वज्ञाय नमः। ओम परमात्मने नमः। ओम सोम सूर्याग्निलोचनाय नमः। ओम हविषे नमः। ओम विघ्नमयाय नमः। ओम सोमाय नमः। ओम पंचवक्त्राय नमः। ओम सदाशिवाय नमः। ओम विश्वेश्वराय नमः। ओम वीरभद्राय नमः। ओम गणनाथाय नमः। ओम प्रजापतये नमः। ओम हिरण्यरेतसे नमः। ओम दुर्धर्षाय नमः। ओम गिरीशाय नमः। ओम गिरीशाय नमः। ओम अनघाय नमः। ओम भुजंगभूषणाय नमः। ओम भर्गाय नमः। ओम गिरिधरणे नमः। ओम गिरिप्रियाय नमः। ओम कृत्तिवाससे नमः। ओम पुरारातये नमः। ओम भगवते नमः। ओम प्रमदाधिपाय नमः। ओम मृत्युंजयाय नमः। ओम सूक्ष्मतनवे नमः। ओम जगद्व्यापिने नमः। ओम जगद्गुरवे नमः। ओम व्योमकेशाय नमः। ओम महासेनजनकाय नमः। ओम चारुविक्रमाय नमः। ओम रुद्राय नमः। ओम भूतपतये नमः। ओम स्थानवे नमः। ओम अहिर्बुद्ध्याय नमः। ओम दिगंबराय नमः। ओम अष्टमूर्तये नमः। ओम अनेकात्मने नमः। ओम सात्विकाय नमः। ओम शुद्धविग्रहाय नमः। ओम शाश्वताय नमः। ओम कंडपरशवे नमः। ओम अजाय नमः। ओम पार्श्वविमोचकाय नमः। ओम मृडाय नमः। ओम पशुपतये नमः। ओम देवाय नमः। ओम महादेवाय नमः। ओम अव्ययाय नमः। ओम हरये नमः। ओम पूषन्तमिले नमः। ओम अव्यग्राय नमः। ओम विशालवरहराय नमः। ओम हराय नमः। ओम भगनेत्रविधे नमः। ओम अव्यक्ताय नमः। ओम सहस्राक्षाय नमः। ओम सहस्रपदे नमः। ओम अपवर्गपदाय नमः। ओम अनंताय नमः। ओम तारकाय नमः। ओम परमेश्वरनाम पूजां समर्पयामि।